नमस्कारः मित्राणि। एतत् ड्र्यागन् फ्रूट् सस्यमस्ति। एतेषां सस्यानां सस्यावापः भारतदेशे 90 दशके आरब्धः। अस्माकं देशे कर्नाटकः, केरलः, तमिळ्नाडुः, महाराष्ट्रः, गुजरात्, ओडिशा, आन्ध्रप्रदेशः, पश्चिमबङ्गालः इत्यादिषु राज्येषु एतानि फलानि उत्पद्यन्ते। एतेन फलेन खादनेन रोगनिरोधकशक्तिः वर्धयति, अतः आरोग्यार्थम् उत्तमम्। इदं फलं कमलपुष्पेण सदृशम् अस्ति इति कमलं फलम् इति नामधेयं गुजरात् राज्यस्य पूर्वमुख्यमन्त्रिणा विजयरूपाणि महोदयेन कृतमस्ति। सामान्यतया श्वेतवर्णानां तथा रक्तवर्णानां फलानि विपण्यां लभ्यन्ते। एतस्मिन् फले कृष्णवर्णानां बीजानि सन्ति किल, एतैः बीजैः नूतनानि सस्यानि वर्धयितुं शक्यन्ते। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।